पद्माय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। प्रणव सूर्य परमात्मा देवता देवी गायत्री छन्दः ओम प्राणायामे विनियोगः ओम भुवं जनां तव तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। आपो ज्योतिरसमृतं ब्रह्म भूरस्वरों श्रीमन्महागणाधिपतये नमः। गणपती नमस्कार। श्रीमन्महागणाधिपतये नमः। श्रीमन्महागणाधिपतये नमः। छत्रपती शिवाजी महाराज देवताभ्यो नमो नमः। आदित्यादि सर्वदेवताभ्यो नमो नमः। दुर्गा भवानी कुलदेवताभ्यो नमो नमः। सर्वदेवताभ्यो नमो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। निमिघ्नमस्तु। सुमुखशैकदन्तश कपिलो गजकर्णका लम्बोदरस्य विकटो विघ्नाशो गणाधिपः धूम्रकेतो गणाधशो बालचन्द्रो गजानना द्वादशेतानि नामानि यः परे चिन्यारणे विद्यारम्भे विवाहे च संग्रामे संकटे चैव विघ्नतः संजायते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वदा कार्येषु नास्ति तेषां मङ्गलम् एषां सो भगवान् मङ्गलायनं हरिं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव लक्ष्मीपदे चग्रग्रामे लाभस्तेषां जयस्तेषां कुतस्तेषां प्रायः एषामिने वर्षामोरदस्वशनाथः विनायकं ब्रह्मा विष्णु महेश्वरां पूजये सासुरासुरैः सर्वविघ्नहरे तस्मै गणाधिपतये नमः। सर्वेषाराध्यकार्येषु देवा सिद्धेशां ब्रह्मेशां जनार्दनः वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। महागणपति देवताभ्यो नमो नमः। आवाहनार्थे अक्षतां समर्पयामि। आवाहनार्थे अक्षतां समर्पयामि। आसनार्थे अक्षतां आसनार्थे अक्षतां समर्पयामि। नमस्कारं समर्पयामि। स्वप्रदीपितमस्तु। महागणपति देवताभ्यो नमो नमः। महागणपति देवताभ्यो नमो नमः। पाद्यं सुपाद्यं समर्पयामि। अर्घ्यं समर्पयामि। शुद्धोदकं स्नानं समर्पयामि। नमस्कारं समर्पयामि। स्वप्रदीपितमस्तु। महागणपति देवताभ्यो नमो नमः। पाद्यं सुपाद्यं समर्पयामि। अर्घ्यं समर्पयामि। शुद्धोदकं स्नानं समर्पयामि। नमस्कारं समर्पयामि। महागणपति देवताभ्यो नमो नमः। महागणपति देवताभ्यो नमो नमः। हरिद्रां कुङ्कुमं च सौभाग्यद्रव्याणि च समर्पयामि। धूपं दर्शयामि। दीपं दर्शयामि। नमस्कारं समर्पयामि। महागणपति देवताभ्यो नमो नमः। धूपं दर्शयामि। दीपं दर्शयामि। नमस्कारं समर्पयामि। महागणपति देवताभ्यो नमो नमः। धूपं महागणपति देवताभ्यो नमो नमः। धूपं दर्शयामि। दीपं दर्शयामि। नमस्कारं समर्पयामि। सुप्रदीपितमस्तु। महागणपति देवताभ्यो नमो नमः। महागणपति देवताभ्यो नमो नमः। धूपं दर्शयामि। दीपं दर्शयामि। नमस्कारं समर्पयामि। पयोदजनं चैव शर्करां मधुसंयुक्तं पञ्चामृतं स्नानं समर्पयामि। महागणपति देवताभ्यो नमो नमः। पयं स्नानं समर्पयामि। शुद्धोदकं स्नानं समर्पयामि। पयोदजलं चैव शर्करा मधुसंयुक्तं पञ्चामृतं स्नानं समर्पयामि। तयं स्नानं समर्पयामि। शुद्धोदकं स्नानं समर्पयामि। दधि स्नानं समर्पयामि। मधुस्नानं समर्पयामि। शर्करा स्नानं समर्पयामि। घृतं स्नानं समर्पयामि। नमस्कारं समर्पयामि। सुप्रतिविधमसो महागणपतिदेवताभ्यो नमो नमः। महागणपतिदेवताभ्यो नमो नमः। नमस्कारं समर्पयामि। महागणपतिदेवताभ्यो नमो नमः। महागणपतिदेवताभ्यो नमो नमः। महागणपतिदेवताभ्यो नमो नमः। माङ्गलिकमस्नानं उष्णोदकमस्नानं कुर्यात्। महागणपतिदेवताभ्यो नमो नमः। प्रतिष्ठाप्य महागणपतिदेवताभ्यो नमो नमः। प्रतिष्ठाप्य महागणपतिदेवताभ्यो नमो नमः। प्रतिष्ठाप्य नमस्कारं समर्पयामि। महागणपतिदेवताभ्यो नमो नमः। वस्त्रोपवस्त्रार्थे कार्पासवस्त्राणि च समर्पयामि। हरिद्रां कुङ्कुमं च सौभाग्यद्रव्याणि च समर्पयामि। हरिद्रां कुङ्कुमं च सौभाग्यद्रव्याणि च समर्पयामि। अलङ्कारार्थे अक्षतां समर्पयामि। कालोद्भव दूर्वाङ्कुरां च समर्पयामि। सुप्रतिदितमस्तु महागणपति देवताभ्यो नमो नमः। दूर्वाङ्कुरां च समर्पयामि। सुप्रतिदितमस्तु महागणपति देवताभ्यो नमो नमः। धूपं दर्शयामि, दीपं दर्शयामि, नमस्कारं समर्पयामि। सुप्रतिदितमस्तु महागणपति देवताभ्यो नमो नमः। ॐ प्राणाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। ॐ प्राणाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। हस्तप्रक्षालं मुखप्रक्षालं समर्पयामि। नमस्कारं समर्पयामि। फलहार भक्ष्यभोज्यं च नैवेद्यं प्रतिगृह्यतां। फलहार नैवेद्यं समर्पयामि। मुखवासार्थे पहिले विडे मुखवासार्थे पूगीफलं ताम्बूलं समर्पयामि। नमस्कारं समर्पयामि। महानीलाञ्जनदीपं समर्पयामि। सुखकर्ता दुःखहर्ता वार्ता विघ्नाजी नुर्वी पूर्वी प्रेम कृपा जयाजी सर्वांगी सुंदर पुरुषेंदुराजे कंठी सळके माळ मुक्ता फळांचे जय देव जय देव जय मंगलमूर्ती दर्शन मात्रे मन कामना पूर्ती जय देव रत्न खचिता फरा तुझ गौरी कुमरा चंदनाची ओटी कुंकुम केशरा हिरे जडित मुकुटा शोभे सोबरा ऋणजन दोनो पुरे चरणे घागुरिया जय देव जय मंगलमूर्ती दर्शन मात्रे मन कामना पूर्ती जय देव लंबोदर पीतांबर फणिवर वंदना सर्व सोंड वक्र तुंड त्रिनयना दास रामाचा वाटपा हे सदना संकटी पावावे निर्वाणी रक्षावे सुरवर वंदना जय देव जय मंगलमूर्ती दर्शन मात्रे मन कामना पूर्ती जय देव मानिलांजन दीपं समर्पयामि। नमस्कारं समर्पयामि। ओम यज्ञेन यज्ञमजन्त देवास्तानि धर्माणि प्रथमान्यासन्ते नाकं महिमान सचन्त्यत्र पूर्वे साध्याः सन्ति देवाः। मन्त्रपुष्पं समर्पयामि, अक्षतां समर्पयामि, नमस्कारं समर्पयामि। आवाहनं न जानामि, न जानामि त्वाचन पूजा च जानामि। क्षम्यतां परमेश्वर, मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर, यत्पूजितं मया देव परिपूर्णा तदसु मे। महागणपतिदेवताभ्यो नमो नमः। प्रार्थनां समर्पयामि, नमस्कारं समर्पयामि। कल्याणं चिन्तितं कार्यं चिन्तितार्थमनोरथः देवद्विजप्रसादेन सर्वे अर्थाः भवन्तु ते। कल्याणमस्तु, दीर्घमायुः, यशस्वी भव। महागणपति देवता पूजनानन्तरम् अष्टादिलोकपालदेवताभ्यो नमो नमः। अष्टविषयेन नमस्कार करोतु। आदित्यादि अष्टादिलोकपालदेवताभ्यो नमो नमः। पूर्वदिग्दक्षिणेन्द्राय नमः, अग्नये नमः, वायवे नमः, सोमाय नमः, सोमं वायामि, ईशान्याय नमः, शन्यामि इति दिक्पालान् तत्र पूर्णपात्रे अक्षरपुञ्जे वाक्षरां समर्पयामि, नमस्कारं समर्पयामि। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। केशवं प्रति गच्छति। नमस्कारं समर्पयामि। दीपदेवताभ्यो नमो नमः। बोधिपब्रह्मकल्पं ज्योतिषां प्रवरणेय यावत् पूजा समाप्ति तावत्त्वं सुस्थिरो भव। दीपदेवताभ्यो नमो नमः। नमस्कारं समर्पयामि। कालोद्भव पुष्पाणि च समर्पयामि, नमस्कारं समर्पयामि। दीपदेवताभ्यो नमो नमः। दीपदेवताभ्यो नमो नमः। नमस्कारं समर्पयामि। दीपदेवता पूजनानन्तरं कलशदेवता पूजनं करिष्ये। कलशस्य मुखे विष्णु, कण्ठे रुद्रसमाश्रितः, मूल तत्र स्थितो ब्रह्मा, मध्ये मात्र स्थितः, कुक्षजो सागरा सप्तदीपसुन्दरः, ऋग्वेदो यजुर्वेदो सामवेदो ऋतुना, अङ्गे चैता सर्वे कलशन्तो समाता, गङ्गे च यमुने चैव गोदावरी सरस्वती, नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधे कुरु। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते। एक फूल दे। नारायणे नमोस्तुते। नमस्कारं समर्पयामि। कलशदेवताभ्यो नमो नमः। अक्षता कलशदेवताभ्यो नमो नमः। अलङ्कारार्थे अक्षतां समर्पयामि, नमस्कारं समर्पयामि। हरि ओम्। आगच्छ देवदेवेशो तेजराशो जगत्पदे, क्रियमाणां मया पूजा गृहाण परमेश्वर। श्री शिवदेवताभ्यो नमो नमः। आवाहनार्थे अक्षतां समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। आसनार्थे अक्षतां समर्पयामि, नमस्कारं समर्पयामि। सुप्रतिगीतमल्लो श्री शिवदेवताभ्यो नमो नमः। पाद्यं सुपाद्यं समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। पाद्यं सुपाद्यं समर्पयामि। अर्घ्यं समर्पयामि। शुद्धोदकं स्नानं समर्पयामि, नमस्कारं समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। पाद्यपूजनानन्तरं पयोदधिन्नं चैव शर्करां मधुसंयुक्तं पञ्चामृतं स्नानं समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। पञ्चामृतं स्नानान्तरम् अभिषेकं स्नानं कुर्यात्। श्री शिवदेवताभ्यो नमो नमः। पयोदधिन्नं चैव शर्करां मधुसंयुक्तं पञ्चामृतं स्नानं समर्पयामि। पञ्चामृतं स्नानान्तरं पञ्चामृतशेषनैवेद्यं समर्पयामि। ॐ प्राणाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। हस्तप्रक्षालं समर्पयामि, मुखप्रक्षालं समर्पयामि, नमस्कारं समर्प। दुसरा विषय मुखवासाते भोगीपदं ताम्बूलं समर्पयामि, नमस्कारं समर्पयामि। पञ्चामृतमस्नानान्तरम् अभिषेकमस्नानं कुर्यात्। पनिशमेंट फक्त राहायचं। अभिषेकं स्नानं कुर्यात्। सूरासां ब्रह्मा विष्णु महेश्वरा वासुदेवो जगन्नाथा संघर्षिणि भो प्रद्युम्ना निरुद्धन्तु भवन्तो यावे अखण्डे वर्णा पौना चैव धनाध्यक्ष सदाशिवः ब्रह्मणा सहिता देशरां पान्तु सदा कीर्तिलक्ष्मी तुजन्मे गात्रस्य शब्दां क्रियामति बुद्धिरजावपुरुषां देशां एके त्वां भियञ्चन्तु देववत्या समाप्ता आदिशर्मा बुधदेवजार्या ग्रहास्मान् भियञ्चन्तु राहुकेतु सबर्दा देवदान गन्धर्वा संपन्ना ऋषय मनोगाव देवमातरेव च देवपत्रोद्मान्नागा दैत्यासुरशाकना अस्त्राणि सर्वशस्त्राणि औषधानि च रत्नानि सरिता सागरा जलव्यानजः एते त्वां भिषिञ्चन्तु सर्वकामार्थसिद्धये बलाससे साध्याय अभिषेकैकमुष्टि शान्ति पुष्टि शान्तुः। अभिषेकं स्नानं समर्पयामि। अभिषेकं स्नानान्तरं माङ्गलिकं स्नानम् उष्णोदकं स्नानं कुर्यात्। श्री शिवदेवताभ्यो नमो नमः। श्री शिवदेवताभ्यो नमो नमः। माङ्गलिकं स्नानम् उष्णोदकं स्नानं कुर्यात्। प्रतिष्ठाप्य वस्त्रोपवस्त्रार्थे कार्पासवस्त्राणि च समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। वस्त्रोपवस्त्रार्थे कार्पासवस्त्राणि वस्त्रोपवस्त्रार्थे कार्पासवस्त्राणि च समर्पयामि। नमस्कारं समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। हरिद्रां कुङ्कुमं च सौभाग्यद्रव्याणि च समर्पयामि। नानापरिमलद्रव्याणि च समर्पयामि। अष्टगन्धे नानापरिमलद्रव्याणि च समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। नमस्कारं समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। धूपं दर्शयामि, दीपं दर्शयामि, नमस्कारं समर्पयामि। सुप्रतिगीतमर्दो श्री शिवदेवताभ्यो नमो नमः। विविध पुष्पाणि च समर्पयामि। नमस्कारं समर्पयामि। सुप्रतिगीतमर्दो श्री शिवदेवताभ्यो नमो नमः। विविध पुष्पाणि च समर्पयामि। अलङ्कारार्थे अक्षतां समर्पयामि। नमस्कारं समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। विविध पुष्पाणि च समर्पयामि। नमस्कारं समर्पयामि। नमस्कारं श्री शिवदेवताभ्यो नमो नमः। नमस्कारं समर्पयामि। धूपं दर्शयामि, दीपं दर्शयामि, नमस्कारं समर्पयामि। धूपं दर्शयामि, दीपं दर्शयामि, नमस्कारं समर्पयामि। धूपं दर्शयामि, दीपं दर्शयामि, नमस्कारं समर्पयामि। शर्कराखाद्यं समर्पयामि। ॐ प्राणाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। श्री शिवदेवताभ्यो नमो नमः। नैवेद्यामध्ये पानीयं समर्पयामि। ॐ प्राणाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। फलहार भक्ष्य भोजन च नैवेद्यां प्रतिगृह्यतां। फलहार नैवेद्यां समर्पयामि। नमस्कारं समर्पयामि। सुप्रतिगीतमर्दो श्री शिवदेवताभ्यो नमो नमः। श्री शिवदेवताभ्यो नमो नमः। आरती धूपं दर्शयामि, दीपं दर्शयामि, नमस्कारं समर्पयामि। श्री शिवदेवताभ्यो नमो नमः। ॐ यज्ञेन यज्ञमयजन् देवासानि धर्माणि प्रथमान्यासन् देहनाकं महिमाना सचन् तत्र पूर्वे। साध्याः सन्ति देवाः। मन्त्रपुष्पं समर्पयामि, अक्षतां समर्पयामि, नमस्कारं समर्पयामि। अनेन कृत षोडोपचार पूजनेन श्री शिवदेवता प्रियन्तां फलहार भक्ष्य भोजन च नैवेद्यं प्रतिगृह्यताम्। फलहार नैवेद्यं समर्पयामि, नमस्कारं समर्पयामि। अनेन कृत षोडोपचार पूजनेन श्री शिवदेवता प्रियन्तां महानीलाञ्जनदीपं समर्पयामि। अर्चनितो धूपं दर्शयामि, दीपं दर्शयामि, नमस्कारं समर्पयामि। जे काय मागणं आहे ते सगळं मागून घ्यायचं। सर्व कार्यामध्ये यश समृद्धी प्राप्त हो, कुठल्याही प्रकारचं दुःख यातना वगैरे काही येऊ नयेत आणि सर्व कार्यामध्ये सतत विजय मिळत राहो आणि ज्या काही मी मनोकामना व्यक्त करीत आहोत त्यांच्या मनोकामना लवकरात लवकर पूर्ण हो म्हणून प्रार्थना करायची। आवाहनं न जानामि न जानामि कदाचन पूजा च जानामि क्षम्यतां परमेश्वर कल्याणं चिन्तितं कार्यं चिन्तितार्थमनोरथः देवद्विज प्रसादेन सर्वे अर्था भवन्तु ते। कल्याणमस्तु दीर्घमायु यशस्वी भव।